कीर्तिवृद्धिं दधातु मे। क्षुत्पिपासां मलाजिष्टाम् अलक्ष्मीं नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वान् निर्णुतु मे गृहात्। गन्धद्वारां दुराधृष्टां नित्यपुष्टान् करिष्यणिम्। ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियं मनसः काममाकोतिं कीर्तिवृद्धिं दधातु मे। क्षुत्पिपासां मलाजिष्टाम् अलक्ष्मीं नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वान् निर्णुतु मे गृहात्। गन्धद्वारां दुराधृष्टां नित्यपुष्टान् करिष्यणिम्। ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियं मनसः काममाकोतिं।